පාලි භාෂාවෙන් කෙරෙන ධර්මානුශාසනාව බුද්ධ ජයන්ති ත්‍රිපිටක ග්‍රන්ථමාලාවේ සූත්‍ර පිටකයට අයත් සුපිරිසිදු බුදු වදන් පාලි භාෂාවෙන් අදත් ඔබ වෙතගෙන එන්නේ අපගේ කල්යාණ මිත්‍රයාණන් වහන්සේ අවසරයි පූජ්‍යපාද කපුරු දෙමියේ ප්‍රියදස්සන ස්වාමීන්ද්‍රයාණන් වහන්සේ नमो तस्स भगवतु अरहतु सम्मा सम्बुद्धस्स बुद्ध जयंती त्रिपिटक ग्रंथमालावे सूत्र पिटकेट आयात अंगुत्तर निकाय फलमोन पोत्वहांसी ठीक निपाते लोन फल वर्गे लोन फलवग्गु फलमोन सूत्रे तीनिमानि भिक्कवे कसकस गहपतिस्स अच्छायिकानि करणीयानि कतमानि तीनि इद भिक्कवे कसको गहपति सीघ सीघं खेत्तं सुकट्ठं करोति सुमति कतं सीघ सीघं खेत्तं सुकट्ठं करित्वा सुमति कतं सीघ सीघं बीजानि पतिठापेति सीघ सीघं बीजानि पतिठापित्वा सीघ सीघं उदकं अभिनेतिपि अपनेतिपि इमानि को भिक्कवे तीनि कस्स कस्स गहपति सा चायिकानि करणीयानि कस्स खोतं भिक्कवे कस्स कस्स गहपतिस्स नत्थि सा इद्धिवानुभावो वा अज्येव मे धन्यानि जायन्तु स्वेव गभीनि होन्तु उत्तरस्वेव पच्छन्तुति अथको भिक्कवे होतिसो समयो यन्तस्स कस्स कस्स गहपतिस्स तानि धन्यानि उतुपरिणामीनि जायन्तिपि गभीनिपि होंति पच्छन्तिपि एवमेव को भिक्कवे तीनिमानि भिक्कुस्स अच्चायिकानि करणीयानि कथमानि तीनि अधिशील सिक्खा समादानं अधिचित्त सिक्खा समादानं अधिपञ्ञा सिक्खा समादानं इमानि को भिक्कवे तीनि भिक्कुस्स अच्चायिकानि करणीयानि तस्सखोतं भिक्कवे भिक्कुनो नत्थि सा इद्दिवा आनुभावो वा अज्येव मे अनुपादाय आसवेहि चित्तं विमुच्यतु स्वेवा उत्तरस्वेवाति अथको भिक्कवे होतिसो समयो यन्तस्स भिक्कुनो अधिशीलंपि सिक्खतु अधिचित्तंपि सिक्खतु अधिपञ्ञंपि सिक्खतु अनुपादाय आसवेहि चित्तं विमुच्यति तस्मात् हि भिक्कवे एवं सिक्खितब्बं तिब्बो नो छन्दो भविष्यति अधिशील सिक्खा समादाने तिब्बो छन्दो भविष्यति अधिचित्त सिक्खा समादाने तिब्बो छन्दो भविष्यति अधिपञ्ञा सिक्खा समादानेति एवं हि वो भिक्कवे सिक्खिता बन्ति देवन सूत्रय तीनिमानि भिक्कवे अन्यतिथ्या परिभाजका पविवेकानि पञ्ञापेन्ति कथमानि तीनि चीवर पविवेकं पिंडपात पविवेकं सेनासन पविवेकं तत्रिदं भिक्कवे अन्यतिथ्या परिभाजका चीवर पविवेकस्मिन् पञ्ञापेन्ति सानानि पिधारयन्ति मसानानि पिधारयन्ति छवदुस्सानि पिधारयन्ति पंशुकूलानि पिधारयन्ति किरीटकानि पिधारयन्ति अजिनानि पिधारयन्ति अजिनक्षिपां पिधारयन्ति कुशचीरां पिधारयन्ति वाकचीरां पिधारयन्ति
ఫలక చీరంపి ధారయంతి కేశ కంబలంపి ధారయంతి వాల కంబలంపి ధారయంతి ఉలుక పక్కి కంపి ధారయంతి ఇదం కో భిక్కవే అన్య తిథ్యా పరిభాజక చీవర పవివేకస్మిన్ పన్యాపింతి తత్రిదం భిక్కవే అన్య తిథ్యా పరిభాజక పిండపాత పవివేకస్మిన్ పన్యాపింతి साक भक्का होंती सामाक भक्का होंती नीवार भक्का होंती दद्दुल भक्का होंती हट भक्का होंती खन भक्का होंती आचाम भक्का होंती पिन्याक भक्का होंती तिन भक्का होंती गोमय भक्का होंती वनमूल फलाहारा यापेंति पवत्थ फलभोजी इदं को भिक्कवे अन्य तिथ्या परिभाजका पिंडपात पविवेकस्मिन् पन्यापेंति तत्रिदं भिक्कवे अन्य तिथ्या परिभाजका सेनासन पविवेकस्मिन् पन्यापेंति अरण्यं रुखमूलं सुसानं वनपत्थं अभोकासं फलालपुञ्जं भुसागारं इदं को भिक्कवे अन्य तिथ्या परिभाजका सेनासन पविवेकस्मिन् पन्यापेंति इमानि को भिक्कवे तीनि अन्य तिथ्या परिभाजका पविवेकानि पन्यापेंति तीनि को पनिमानि भिक्कवे इमस्मिन् धम्म विनये भिक्कुनो पविवेकानि कथमानि तीनि इद भिक्कवे भिक्कु शीलवाच होति दुःशील्यांचस्स पहिनं होति तेन च विवित्तो होति सम्मादिट्ठिको होति मिच्छादिट्ठिचस्स पहिना होति ताय च विवित्ता होति खीनासवो होति आसवाचस्स पहिना होन्ति तेहि च विवित्तो होति यतो को भिक्कवे भिक्कु शीलवा होति दुःशील्यांचस्स पहिनं होति तेन च विवित्तो होति सम्मादिट्ठिको होति मिच्छादिट्ठिचस्स पहिना होति ताय च विवित्तो होति खीनासवोच होति आसवाचस्स पहिना होन्ति तेहि च विवित्तो होति अयं उच्यते भिक्कवे भिक्कु अगपत्तु सारपत्तु शुद्धो सारे पतिठितो सेयथापि भिक्कवे कसकस्स गहपतिस्स संपन्न संपन्नं सालिख्यत्तं तमेनं कस्सको गहपति शीघ्र शीघ्र वपापेय शीघ्र शीघ्र वपापित्वा शीघ्रशीघ्रं संघरापेय शीघ्रशीघ्रं संघरापित्वा शीघ्रशीघ्रं उब्भापेय शीघ्रशीघ्रं उब्भापित्वा शीघ्रशीघ्रं पुञ्जंकारापेय शीघ्रशीघ्रं पुञ्जंकारापित्वा शीघ्रशीघ्रं मद्दापेय शीघ्रशीघ्रं मद्दापित्वा शीघ्रशीघ्रं फलालानि उद्धरापेय शीघ्रशीघ्रं फलालानि उद्धरापित्वा शीघ्रशीघ्रं भुषिकं उद्धरापेय शीघ्रशीघ्रं भुषिकं उद्धरापित्वा शीघ्रशीघ्रं ओपुनापेय शीघ्रशीघ्रं ओपुनापित्वा शीघ्रशीघ्रं अतिहरापेय शीघ्रशीघ्रं अतिहरापित्वा शीघ्रशीघ्रं कोट्टापेय शीघ्रशीघ्रं कोट्टापित्वा शीघ्रशीघ्रं तुषाणि उद्धरापेय एवमस्तु तानि भिक्कवे कसकस्स गहपतिस्स तानि धन्यानि अग्गपत्तानि सारपत्तानि शुद्धानि सारे पतिष्ठितानि शुद्धानि सारे पतिष्ठितानि एवमेव को भिक्कवे भिक्कु शीलवाच होति दुःशील्यांचस्स पहिनं होति
तेन च विविक्तो होति सम्मा दिट्ठिको च होति मिथ्या दिट्ठि चस्स पहीना होति ताय च विविक्तो होति घेनासवो च होति आसवा चस्स पहीना होन्ति तेहि च विविक्तो होति अयं उच्यति भिक्खवे भिक्खु अग्गपत्तो सारपत्तो शुद्धो सारे पतिष्ठितोति एवमेव को भिक्खवे भिक्खु शीलवाच होति दुःशील्यं च सपहीनं होति तेन च विवित्तो होति सम्मादिट्ठिको च होति मिथ्यादिट्ठि च सपहीना होति थाय च विवित्तो होति खेनासवो च होति आसवाचस्य पहीना होन्ति तेहि च विवित्तो होति अयं उच्यति भिक्खवे भिक्खु अग्गपत्तो सारपत्तो शुद्धो सारे पतिष्ठितोति। तुंगन सूत्रे से यथापि भिक्खवे शरद समये विद्धे विगतवलाहके देवे आदिच्यो नभं आदिच्यो नभं अभ्युस्सक्कमानो आदिच्यो नभं अभ्युस्सक्कमानो सब्बं आकाशगतं तमगतं अभिविहच्च भासते च तपते च विरोचते च एवमेव को भिक्खवे यतो आर्यश्रावकस्य विरजं वीतमलं धम्मचक्खुं उदपादि सहदस्सनुपादा भिक्खवे आर्यश्रावकस्य तीनि संयोजनानि पह्यन्ति सक्काय दिट्टि विचिकिच्छा शीलब्बत परामासो अथापरा द्विहि धम्मे नीयाति अभिज्ञाय च व्यापादेन च सो विविच्येव कामेहि प्रियालं पठमं ध्यानं उपसंपद्य विहरति तस्मिन् भिक्खवे समये आर्यश्रावको कालं करेये नत्थितं संयोजनं येन संयोजनेन संयुक्तो आर्यश्रावको पुन इमं लोकं आगच्छेयाति। हतरवन सूत्रे तिस्सो इमा भिक्खवे परिसा कतमा तिस्सो अग्गवती परिसा वग्गा परिसा समग्गा परिसा कतमा च भिक्खवे अग्गवती परिसा इद भिक्खवे यस्सं परिसायं थेरा भिक्खु न बाहुलिका हुन्ति न सातलिका ओक्कमने निखित धुरा पविवेके पुब्बंगमा विरियं आरभन्ति अपत्तस पत्तिया अनधिगतस अधिगमाय असच्चिकतस सच्चिकिरियाय तेषां पश्चिमा जनता दिट्ठानुगतिना पञ्जति सापि होति न बाहुलिका न साथलिका ओक्कमने निखित्त धुरा पविवेके पुब्बंगमा विरियं आरभति अपत्तस पत्तिया अनधिगतस अधिगमाय असच्चिकतस सच्चिकिरियाय अयं उच्यति भिक्खवे अग्गवती परिसा कतमा च भिक्खवे वग्गा परिसा इद भिक्खवे अस्सं परिसायं भिक्खु भण्डन जाता कला जाता विवादापन्ना अन्यमन्यं मुख सत्तीहि वितुदन्ता विहरन्ति अयं उच्यति भिक्खवे वग्गा परिसा कतमा च भिक्खवे समग्गा परिसा इद भिक्खवे अस्सं परिसायं भिक्खु समग्गा सम्मोदमाना अविवदमाना खीरोदकी भूता अन्यमन्यं पियचक्खुहि संपस्सन्ता विहरन्ति अयं उच्यति भिक्खवे समग्गा परिसा यस्मिन् भिक्खवे समये भिक्खु समग्गा सम्मोदमाना अविवदमाना खीरोदकी भूता अन्यमन्यं पियचक्खुहि संपस्सन्ता विहरन्ति बहुं भिक्खवे भिक्खु तस्मिन् समये पुण्यं पसवन्ति ब्रह्मं भिक्खवे विहारं तस्मिन् समये भिक्खु विहरन्ति यदिदं
මුදිතාය චේතෝ විමුක්තිය පමුදිතස්ස පීති ජායති පීති මනස්ස කායෝ පස්සම්බති පස්සද්ධ කායෝ සුඛං වේදියති සුඛිනෝ චිත්තං සමාධියති සේයථාපි භික්කවේ උපරිපබ්බතේ තුල්ලපසිතකේ දීවී වසන්තේ තං උදකං යථානින්නම් පවත්තමානං පබ්බත කන්දර පදර සාඛා පරිපූරේති පබ්බත කන්දර පදර සාඛා පරිපූරා කුස්සුභේ පරිපූරෙන්ති කුස්සුභා පරිපූරා මහාසුභේ පරිපූරෙන්ති මහාසුභා පරිපූරා කුන්නදියෝ පරිපූරෙන්ති කුන්නදියෝ පරිපූරා මහානදියෝ පරිපූරෙන්ති මහානදියෝ පරිපූරා සමුද්දං පරිපූරෙන්ති ඒවමේව කෝ භික්කවේ යස්මින් සමයේ භික්ඛු සමග්ගා සම්මෝදමානා අවිවදමානා ඛීරෝදකී භූතා අඤ්ඤමඤ්ඤං පියචක්ඛෝහි සම්පස්සන්තා භේරಂತಿ බහුම් භික්කවේ භික්ඛු తస్మిన్ సమయే పుణ్యం పసవంతి బ్రహ్మం భిక్కవే విహారం తస్మిన్ సమయే భిక్ఖు విహరంతి యదిదం ముదితాయ చేతో విముక్తియ పముదితస్స పీతి జాయతి పీతి మనస్స కాయో పస్సంబతి పస్సద్ధ కాయో సుఖం వేదియతి సుఖినో చిత్తం సమాధియతి ඉමා කෝ භික්කවේ තිස්සෝ පරිසාද අදත් බුද්ධ ජයන්ති ත්‍රිපිටක ග්‍රන්ථ මාලාවේ සූත්‍ර පිටකයට අයත් සුපිරිසුදු බුදු වදන් පාලි භාෂාවෙන් ඔබ වෙත ගෙන ආවේ අපගේ කල්යාණ මිත්‍රයාණන් වහන්සේ අවසරයි පූජ්‍යපාද කපුරුදෙණියේ ප්‍රියදස්සන ස්වාමීන්ද්‍රයාණන් වහන්සේ මේ උතුම් ධර්ම දානමය පින් අපගේ වන්දනීය දේශකයාණන් වහන්සේට අත් වේවා ප්‍රාර්ථනා පරිදි සසර පැතුම් ඉටු වේවා ඔබ සැමට තෙරුවන් සරණයි.